नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। शंकराचार्यं केशवं महोदय पूर्वपक्ष तत्र प्रथमतः तेषां पूर्वपक्षसूत्रं किमस्ति? प्रतिषेधादिति चेन्न शारीरात् इति। नाम ज्ञानिनां नाम ये ब्रह्मज्ञानिनः सन्ति तेषामपि उत्क्रान्तिरस्ति वा न वा इति विचारः सद्यः चलति। तत्र ते एवं वदन्ति न तस्य प्राणा उत्क्रामन्ति इति श्रुत्या शारीरात् आत्मनः प्राणानाम् उत्क्रान्तिप्रतिषेधः कृतः। नाम आत्मानं विहाय प्राणाः न गच्छन्ति इति। एवञ्च प्राणोपाधिकः एव आत्मा तिष्ठति, अतः सोपाधिकस्य तस्य उत्क्रान्तिरुपपद्यते इति पूर्वपक्षः। तत्र सिद्धान्तः उच्यते न तस्य प्राणा उत्क्रामन्ति इत्यत्र तस्य नाम प्राणानाम् उत्क्रान्तिप्रतिषेधः शरीरादेव न शारीराद् आत्मनः इति। तत्र हेतुः कः उक्तः? बृहदारण्यके उत्क्रान्तिविचारे प्राणानाम् उत्क्रान्तिर्नास्ति इति प्रतिषेधानन्तरं प्राणानाम् उत्क्रान्त्यभावे शरीरमिदं मृतं न स्यात् इत्याशङ्कायां स उच्छ्वयति आध्मायति आध्मातो मृतश्चेते इति सर्वत्र शरीरधर्माणामेव श्रूयमाणत्वात् शरीरादेव प्राणानां प्रतिषेधः न तु शारीराद् आत्मनः। एवञ्च तत्र किं भवति? अज्ञानिनां नाम येषां ब्रह्मज्ञानं नास्ति तेषां शरीरात् प्राणानाम् उत्क्रान्तिः भवति। नाम प्राणोपाधिकस्य आत्मनः शरीरात् उत्क्रान्तिर्भवति। ब्रह्मज्ञानिनस्तु प्राणाः अत्रैव समवनीयन्ते, अत्रैव लीनाः भवन्ति। एवञ्च उपाधिरहितस्य आत्मनः उत्क्रान्तिः वक्तुं न शक्यते। अतः अयं विभुः आत्मा, आत्मनः विभुत्वात् उपाधीनां प्रविलये सति उत्क्रान्तिः निरूपयितुं न शक्यते इति सिद्धान्तस्य सारः। तत्रैव मध्ये स्मः। तत्र अयं हेतुः अत्र सिद्धान्तभिरुच्यते। प्रसक्तस्य प्रतिषेधः कर्तव्यः। उत्क्रान्तिः प्राणानाम् उत्क्रान्तिः कस्मात् प्रसक्ता वर्तते? देहात् प्राणानाम् उत्क्रान्तिः प्रसक्ता अज्ञानिनां विषये तथा भवति। अज्ञानिनां यत् स्थूलं शरीरं वर्तते तस्मात् स्थूलशरीरात् प्राणानाम् उत्क्रान्तिः प्रसक्ता। एवञ्च प्रसक्तायाः उत्क्रान्तेः प्रतिषेधः ज्ञानिशरीरे क्रियते। अतः शरीरात् उत्क्रान्तेः प्रसक्तत्वात् तस्यैव निषेधः कर्तव्यः, शारीरात् निषेधः न कर्तव्यः इति, अप्रसक्तत्वादेव इति च तत्र प्रतिपादितम्। किञ्च अपि च चक्षुष्टो वा मूर्ध्नो वा अन्येभ्यो वा शरीरदेशेभ्यः तमुत्क्रामन्तं प्राणोऽनुत्क्रामति प्राणमनुत्क्रामन्तं सर्वे प्राणा अनुत्क्रामन्ति इत्येवम् अविद्वद्विषये सप्रपञ्चम् उत्क्रमणं संसारगमनं च दर्शयित्वा इति नु कामयमानः इत्युपसंहृत्य अविद्वत् कथाम् अथ अकामयमानः इति व्यपदिश्य विद्वांसं यदि तद्विषयेपि उत्क्रान्तिमेव प्रापयेत् असमञ्जसमेव
असमञ्जस एव व्यपदेशः स्यात् तस्मात् अविद्वद्विषये प्राप्तयोः उत्क्रान्तिगत्योः विद्वद्विषये प्रतिषेधः इत्येवमेव व्याख्येयम् व्यपदेशार्थवत्वाय इति। अत्र अधिकरणस्य सारः अत्रैव वर्तते। यतः प्रकरणं पर्यालोच्य अस्माभिः अर्थनिर्णयः कर्तव्यः। तत्र अस्माकम् आन्ध्रदेशे भाषायाम् एवं वदन्ति मुक्कस्य मुक्कार्थः इति। नाम एकं वाक्यमादाय अथवा एकं पदमादाय तस्य इदमर्थः तस्य इदमर्थः इति बालशिक्षणावसरे क्रियते खलु। तथा एकैकं पदमादाय यदि अर्थनिर्णयः क्रियते तर्हि सर्वस्यापि वेदस्य अन्यार्थत्वमेव भवति। विवक्षितार्थसिद्धिः नैव आगच्छति। विवक्षितार्थसिद्धिः कदा आगच्छति? प्रकरणं पर्यालोच्य यदि अर्थनिर्णयः क्रियते। एवञ्च प्रकृते प्रकरणं पर्यालोच्यते चेत् किमस्ति? प्रथमतः किमस्ति तत्र तत्रैव प्रकरणे विभागद्वयं कृतं। कामयमानः अकामयमानः इति। कामयमानः इत्युक्तौ अयमस्ति खलु श्रेयश्च प्रेयश्च इति तत्र कुत्र कठोपनिषदि श्रेयश्च प्रेयश्च इति विभागद्वयं कृतं खलु। अभ्युदयफलं निःश्रेयसफलम् इति। अभ्युदय निःश्रेयसफलवत् कामयमानः इत्युक्तौ यः अभ्युदयं फलं कामयते सः नाम अज्ञानी जीवः। अकामयमानः इत्युक्तौ मोक्षार्थी जीवः इति तत्र विभागद्वयं कृत्वा अज्ञानिजीवविषये एवम् उच्यते। नाम अकामयमानः नाम कामयमानः इत्यारभ्य तस्य चक्षुष्टो वा मूर्ध्नो वा अन्येभ्यो वा शरीरदेशेभ्यः अन्येभ्यो वा शरीरदेशेभ्यः तमुत्क्रामन्तं प्राणोनु उत्क्रामति इत्यादिकं वर्तते। नाम किमस्ति तत्र यः अतीव उत्कृष्ट उपासनादिकं करोति सः सुषुम्ना नाडी द्वारा ब्रह्मरन्ध्रात् बहिरागच्छति। अतः सन्यासिनामपि किञ्चित् तत्र इदं क्रियते। नाम सन्यासिनां यदा तद्भवति तदा उपरितः गच्छन्ति। नाम सन्यासिनः इत्युक्तौ ये उपासकाः सन्ति, ज्ञानिनः इति न, ये उपासकाः सन्ति तेषाम् उपासकानां ब्रह्मरन्ध्रादेव बहिर्गमनम् एवञ्च देवयानमार्गेण ब्रह्मलोकं गच्छन्ति इति प्रसिद्धिः। अतः तत्र संस्कारादिकं तथैव कुर्वन्ति। एवञ्च उत्कृष्टोपासनादिकं ये कुर्वन्ति तेषां ब्रह्मनाडी द्वारा ब्रह्मरन्ध्रात् बहिर्गमनं, सुषुम्ना नाडी द्वारा बहिर्गमनं। ये तु अल्पाल्पकर्म कुर्वन्ति तेषां चक्षुष्टो वा मुखाद्वा बहिः निस्सरणं। ये तु अतीव नीचं पापादिकं कुर्वन्ति तेषाम् अधोदेशात् अधोरन्ध्रात् बहिर्गमनम् इति तत्र प्रकरणे निरूपितं। तदेव चक्षुष्टो वा मूर्ध्नो वा अन्येभ्यो वा शरीरदेशेभ्यः इति उत्क्रान्तिनिरूपणं कृत्वा इत्येवम् अविद्वद्विषये सप्रपञ्चम् उत्क्रमणं संसारगमनञ्च दर्शयित्वा इति नु कामयमानः इति उपसंहृत्य अविद्वत्कथां नाम उत्क्रान्तिं सर्वांशेन उत्क्रान्तिम् उक्त्वा अविद्वत्कथाञ्च तत्र समाप्य अथ अकामयमानः इति मुमुक्षुप्रकरणम् आरब्धम्। नाम इदानीम् अनेन किं ज्ञायते? उत्क्रान्तिः सर्वापि अज्ञानिनः अज्ञानविषये एव सम्भवति। ज्ञानविषये तन्नास्ति इत्येव विभागकरणात् अवगम्यते खलु। एवञ्च विभागं कृत्वा अज्ञानिनः यथा उत्क्रान्तिर्वर्तते तथैव ज्ञानिनोऽपि उत्क्रान्तिं यदि प्रकरणविभागं कृत्वापि वदति श्रुतिः तर्हि प्रकरणस्य नाम एवं विभागकरणमेव अनर्थकं स्यात् खलु। इदानीं तत्र छात्राः सन्ति। छात्रेषु ये
BA कुर्वन्ति ते तत्र गच्छन्तु नाम क्वचित् प्रदेशे गच्छन्तु तत्र हाल् मध्ये सर्वे आगच्छन्तु इत्युक्त्वा MA जनाः अपि तत्रैव गच्छन्तु इत्युच्यते चेत् को लाभः सर्वे विद्यार्थिनः तत्र गच्छन्तु इति साक्षात् वक्तुं शक्यते खलु एकं निमेषं स्थापय इदानीम् आगच्छामि भवतु नाम यदि सर्वेषां विद्यार्थिनाम् आह्वानं कर्तव्यं तर्हि सर्वे विद्यार्थिनः आगच्छन्तु इति वक्तव्यं तत्र विभागं कृत्वा BA जनाः आगच्छन्तु MA जनाः अपि आगच्छन्तु इति न वक्तव्यं सर्वे इति उक्तं चेत् अलम् किञ्च श्रुतौ तु तथा मनुष्यवाक्ये कथञ्चित् भवतु नाम श्रुतिवाक्ये तु तथा न कर्तव्यं खलु तत्रापि इतिनु कामयमानः इति प्रकरणं परिसमाप्य पुनः उत्क्रान्तिः उच्यते चेत् तत्र प्रकरणविभागकरणं व्यर्थं भवति तदेव पश्यतु अथ अकामयमानः इति व्यपदिश्य विद्वांसं यदि तद्विषयेऽपि उत्क्रान्तिमेव प्रापयेत् असमञ्जसः एव व्यपदेशः स्यात् तस्मात् अविद्वद्विषये प्राप्तयोः गत्युत्क्रान्त्योः विद्वद्विषये प्रतिषेधः इत्येवमेव व्याख्येयं व्यपदेशार्थवत्वाय न च ब्रह्मविदः सर्वगतब्रह्मात्मभूतस्य प्रक्षीणकामकर्मणः उत्क्रान्तिः गतिर्वा उपपद्यते निमित्ताभावात् अत्र ब्रह्म समश्नुते इति च एवं जातीयकाः श्रुतयः गत्युत्क्रान्त्योः अभावं सूचयन्ति किञ्च अत्र इतोपि हेतुद्वयं वर्तते इदानीं गमनं वक्तव्यं चेत् नाम इदानीं जीवः देहं त्यक्त्वा देहान्तरं गच्छति इत्यत्र कर्मैव खलु कारणम् इदानीं ज्ञानाग्निदग्धकर्माणम् अमुं जीवं ज्ञानिनं कः कर्मवृन्दः प्रापयति देहान्तरं तत्र प्रापकं किमपि नास्ति निमित्तं किमपि नास्ति देहान्तरं गन्तुं नाम गमनार्थं तत्र निमित्तं किमपि नास्ति किञ्च जीवस्य व्यापकत्वात् सोपाधिकस्यैव गतिर्वक्तव्यम् इदानीं अत्र उपाधिरेव नास्ति भवतु उपाधि प्राणाद्युपाधि वर्तते चेदपि तत्र प्रापकं कर्म तु नास्ति यन्निमित्तं वर्तते गमने तादृश गमनहेतुभूतं कर्म किमपि नास्ति ज्ञानेन सर्वस्यापि कर्मणः दग्धत्वात् अतः तस्य गमनं नैव वक्तुं शक्यते गमनमेव नास्ति चेत् उत्क्रान्तिरपि नास्ति तर्हि किं भवति अत्रैव समश्नुते अत्र ब्रह्म समश्नुते नाम अत्रैव ब्रह्म प्राप्नोति इति एवञ्च अनयापि श्रुत्या पृच्छतु तस्य उत्क्रान्ति नास्ति चेत् सः जीवति इत्यर्थः किं सत्यम् इदानीम् उत्क्रान्तिर्नास्ति चेत् जीवति इत्यर्थः आगच्छति वा इति प्रश्नः खलु तत्र किं भवति शरीरस्य यावत्पर्यन्तं प्राणसम्बन्धः भवति तावत्पर्यन्तम् अयं जीवति इति व्यवहारः खलु इदानीं ज्ञानिनः यदा मरणं तदा किं भवति प्राणादीनां सर्वेषामपि नाम लिङ्गशरीरं यद् वर्तते अनादितः आरभ्य नाम अनादिकालात् आरभ्य एतावत्पर्यन्तम् अस्माभिः सह वर्तते यत् लिङ्गशरीरं तत् लयं प्राप्नोति नाम स्वरूपतः लयः भवति लिङ्गशरीरं मोक्षकाले लिङ्गशरीरस्य लीनत्वात् इदानीं देहस्य प्राणस्य च सम्बन्धः भग्नः देहप्राणयोः सम्बन्धभग्ने सति मृतः इत्येव व्यवहारः जीवति इति न एवञ्च शरीरेण एकः सम्बन्धः आसीत् कर्मद्वारकः सम्बन्धः सः सम्बन्धः इदानीं भग्नः एवञ्च भग्नत्वात् नाम वस्तुतः सर्वेषां किं भवति मम देहः अहं ब्राह्मणः अहं क्षत्रियः अहं स्थूलः अहं कृशः इति ऐक्याभिमानरूप सम्बन्धः कश्चन भवति किन्तु ब्रह्मज्ञानिनाम् ऐक्याभिमानरूप सम्बन्धः भग्नो भवति तथापि प्रारब्धकर्मद्वारकः कश्चन सम्बन्धः नाम काल्पनिकः कश्चन सम्बन्धः गौणः सम्बन्धः भवति सोऽपि सम्बन्धः प्रारब्धकर्मक्षये सति भग्नः अतः अयं मृतः इति व्यवहारः लोके भवत्येव अयं तु अत्रैव ब्रह्म समश्नुते ब्रह्मणि एकीभूतो भवति
अतः उत्क्रान्तिर्नास्ति। उत्क्रान्तिर्नाम गमनार्थं बहिरागमनम् इति। एवं वक्तव्यं नाम देहे स्वामित्वनिवृत्तिः इति। उत्क्रान्तिर्नाम वस्तुतः किमुच्यते इत्युक्तौ देहे स्वामित्वनिवृत्तिः। वस्तुतः देहे स्वामित्वनिवृत्तिः ज्ञानकाले एव सञ्जाता, तर्हि तदा एव वक्तव्यम् उत्क्रान्तिः। किन्तु उत्क्रान्तिशब्दः तदा एव उपयुज्यते यदा देहान्तरं वा लोकान्तरं वा गन्तुं शरीरात् बहिरागच्छति, नाम शरीरे स्वस्वामिभावं त्यजति, तदा उत्क्रान्तिः इत्युच्यते। अवगतं वा? भेदः अवगतः खलु? आचार्य। सः एवञ्च अस्य उत्क्रान्तिर्नास्ति इत्येव वक्तव्यं भवतु। स्मर्यते च, स्मर्यतेऽपि च महाभारते गत्युत्क्रान्त्योः अभावः सर्वभूतात्मभूतस्य सम्यक् भूतानि पश्यतः देवा अपि मार्गे मुह्यन्ति अपदस्य पदैषिणः। भवतु। तत्र किमस्ति? सर्वभूतात्मभूतस्य सर्वभूतानां सर्वप्राणिनाम् आत्मभूतः अयम्। सः सम्यक् भूतानि पश्यतः। सम्यक् इत्युक्तौ तत्र सम्यक्त्वं ब्रह्मतत्त्वरूपेण, नाम सम्यक् ब्रह्मस्वरूपेण भूतानि पश्यतः ज्ञानिनः देवाः अपि मार्गे मुह्यन्ति अपदस्य पदैषिणः। नाम देवाः अपि, नाम ये उत्कृष्टाः इति अस्माभिः चिन्त्यते देवाः, तेऽपि अयं कुत्र गच्छति, अयं ज्ञानी महान् कुत्र गच्छति इति मार्गविषये एव मोहं कुर्वन्ति। अपदस्य नाम पद्यते इति पदं मार्गः। अपदस्य इत्युक्तौ अमार्गकस्य, मार्गरहितस्य, गमनरहितस्य इति तात्पर्यः। गमनरहितस्य तस्य पदैषिणः, गमनम् अन्विषन्तः देवाः अपि मोहमेव प्राप्नुवन्ति इति। नाम तेषां देवानामपि अस्मिन् विषये मोहः वर्तते, अयं तत्त्वज्ञानी कुत्र गच्छति इति। वस्तुतः तत्त्वज्ञानी कुत्रापि न गच्छति मरणानन्तरम्, अत्रैव ब्रह्मणि एकीभूतो भवति इति महाभारते स्पष्टम् उक्तम् इति। अवगतं खलु अयं विषयः? आचार्य। ननु गतिरपि ब्रह्मविदः सर्वगतात्मभूतस्य स्मर्यते। मध्ये कश्चन प्रश्नं पृच्छति, शुक्लः किल वैयासिकिः मुमुक्षुरादित्य मण्डलम् अभिप्रतस्थे पित्रा च अनुगम्य आहूतः भो इति प्रतिशुश्राव इति। नाम शुक्लः न, शुकः किल। तत्र किमपि नास्ति। इदं कथां जानन्ति खलु? व्यासस्य पुत्रः शुकः, सः विरागी एव उत्पन्नः, वैराग्येण सहैव उत्पन्नः। सः तथा गच्छति। कुत्र गच्छति इत्युक्तौ आदित्यमण्डलं गच्छति। अयं ज्ञानी सन्नपि सः सर्वं त्यक्त्वा आदित्यमण्डलं तथा गच्छति। गमनवेलायां व्यासः आह्वयति, स भो इति इत्यादिकं तत्र या कथा वर्तते, कथायां किं ज्ञायते? ज्ञानी अपि शुकः आदित्यमण्डलं प्रति गच्छति इति गमनं ज्ञानिनामपि श्रूयते खलु इति चेत् न सशरीरस्यैव अयं योगबलेन विशिष्टदेश प्राप्तिपूर्वकः शरीरोत्सर्गः इति द्रष्टव्यम्। सर्वभूतदृश्यत्वाद्युपन्यासात्। नाम प्रश्नः अवगतः खलु? शुकः सर्वं त्यक्त्वा आदित्यमण्डलं गन्तुं आदित्यमण्डलं गच्छति, आदित्यमण्डलं प्रति। नाम तदा सर्वे पश्यन्ति, अयमपि व्यासः आह्वयति इत्यादिकं वर्तते। तेनैव ज्ञायते सः सशरीरः सन् योगबलात् गच्छति। अयं शुकः प्राचीनजन्मसु अनुष्ठित योगबलेन, योगफले नाम तादृशयोगबलेन इतः आदित्यमण्डलं सशरीरः एव गन्तुं प्रभवति। किञ्च सः ज्ञानी सम्पन्नः, प्राचीन अनुष्ठानबलादेव, प्राचीनश्रवणादिबलादेव।
एवञ्च ज्ञानी सन्नपि सः देहधारी देहधारित्वात् तस्य गमनम् उपपद्यते देहधारण परिसमाप्त्यनन्तरं मरणानन्तरं लोकान्तरगमनं फलभोगार्थं लोकान्तरगमनं नास्ति इत्येव उच्यते अवगतं नाम यथा अज्ञानिनां मरणानन्तरं फलभोगार्थं स्वर्गलोकगमनं वा अथवा उपासकानां फलभोगार्थं ब्रह्मलोकगमनं वा यथा वर्तते तथा ज्ञानिनां मरणानन्तरं फलभोगार्थं लोकान्तरगमनं किमपि नास्ति इत्येव अत्र उच्यते सशरीरस्य गमनं नास्ति इति नोच्यते न सशरीरस्यैव अयं योगबलेन विशिष्टदेशप्राप्तिपूर्वकः शरीरोत्सर्गः इति द्रष्टव्यं सर्वभूतदृश्यत्वाद्युपन्यासात् सर्वैः भूतैः अयं दृश्यते इत्यनेनैव ज्ञायते सः सशरीरी इति न हि अशरीरं गच्छन्तं सर्वभूतानि द्रष्टुं शक्नुयुः अशरीरस्य गमनं भूतानि द्रष्टुं न शक्नुवन्ति खलु तथा च तत्रैव उपसंहृतं शुकस्तु मारुतात् शीघ्रां गतिं कृत्वा अन्तरिक्षगः इति अत्र पश्यतु शुकस्तु मारुतात् शीघ्रां गतिं कृत्वा अन्तरिक्षगः इति मारुतात् तेन किं ज्ञायते वायवीयं शरीरं धृत्वा इति ज्ञायते अवगतं खलु एवञ्च सशरीरः एव गतः सः नाम अशरीरं नाम मरणानन्तरं यथा अशरीरत्वम् आगच्छति तथा अशरीरः सन् उपाधिरहितस्तु न गतः सः सोपाधिकः एव गतः इत्युक्तौ तत्र योगबलादेव इति तस्मात् अभावः परब्रह्मविदः गत्युत्क्रान्त्योः गतिश्रुतीनां तु विषयम् उपरिष्टाद् व्याख्यास्यामः नाम यत्र ब्रह्मज्ञानिनां गतिश्रूयते तद्विषये नाम गतिश्रुतीनाम् इत्युक्तौ ब्रह्मज्ञानिनाम् इति नास्ति उपासकानां गतिश्रुतयः याः सन्ति तेषां विषये अग्रे एव विचारः वर्तते एतदनन्तरमेव आगमिष्यति तत्रैव पश्यामः इति भवतु अत्र अधिकरणे केऽपि सन्देहाः सन्ति चेत् प्रष्टुं शक्यते आचार्य वदतु आत्मनः तु आत्मा तु विभुः अस्ति तर्हि तस्य गतिः कथं विभुत्वाद् आत्मनः अज्ञानविषयेऽपि कथं गतिः वक्तुं शक्यते इति खलु आम् नाम वस्तुतः आत्मा विभुः तथापि घटाकाशवत् अयं सोपाधिकः परिच्छिन्नः सञ्जातो भवति जीवः जीवद्दशायाम् अयं प्रतिबिम्बरूपः अन्तःकरणपरिच्छिन्नरूपः इत्युच्यते खलु एवञ्च अन्तःकरणस्य गमने सोऽपि गत इव भवति अत एव मध्ये मध्ये वदन्ति ध्यायतीव लेलायतीव इति इवकारं संस्थाप्य गच्छति इव इत्येव अवगतम् नाम अज्ञानिनां गच्छति इव इति इवकारः वर्तते ज्ञानविषये इवकारोऽपि न भवति सः नैव गच्छति गच्छति इव इत्यपि नास्ति यतः ज्ञानिनः नाम ज्ञानिनां मरणानन्तरं सोपाधिकत्वं वक्तुं न शक्यते उपाधयः केऽपि न भवन्ति सर्वे लीनाः भवन्ति उपाधयः अतः अयं निरुपाधिकः सन् ब्रह्मणि एकीभूतो भवति अयं व्यापकः भवति तदनन्तरं परिच्छिन्नः परिमितस्तु नैव भवति अवगतम् वागादिलयाधिकरणं तानि परे तथा ह्यः तानि पुनः प्राणशब्दोदितानि इन्द्रियाणि भूतानि च परब्रह्मविदः तस्मिन्नेव परस्मिन्नात्मनि प्रलीयन्ते कस्मात् तथा हि श्रुतिः एवमेवास्य परिद्रष्टुरिमाः षोडशकलाः पुरुषायणाः पुरुषं प्राप्य अस्तङ्गच्छन्ति भवतु नाम अत्र वस्तुतः सन्देहः न प्रदर्शितः अधिकरणे अल्पमधिकरणं वर्तते
किन्तु एवम् अस्माभिरालोचयितुं शक्यते इदानीं ब्रह्मज्ञानिनः वागादीनि यानि इन्द्रियाणि सन्ति इन्द्रियादीनि सूक्ष्मशरीरं यद् वर्तते तस्य सूक्ष्मशरीरस्य नाम अथवा सूक्ष्मशरीरगताः ये प्राणाः इन्द्रियाणि सर्वमस्ति तस्य सर्वस्यापि कुत्र लयः स्वस्वप्रकृतिषु लयो वा आत्मनि लयो वा इति विचारः अवगतं खलु नाम इदानीं घटस्य भग्ने यथा मृदिलयः भवति तद्वत् वाक् यतः उत्पद्यते इदानीं परिभाषां दृष्ट्वा अवगन्तुं शक्यते तत्र एकैकम् इन्द्रियम् एकैकस्मात् भूतात् उत्पद्यते इति नाम तत्र पृथ्वीतः घ्राणेन्द्रियस्य तथा उत्पत्तिः इत्यादिकं वर्तते खलु तत्र परिभाषायां वर्तते स्पष्टमस्ति एतस्मात् भूतात् अस्य इन्द्रियस्य उत्पत्तिः इत्यादिकम् एवञ्च अत्र शङ्का का इत्युक्तौ इन्द्रियस्य इदानीं ब्रह्मज्ञानिनः यानि इन्द्रियाणि तेषां कुत्र लयः स्वस्वप्रकृतिषु लयो वा नाम पञ्चभूतेषु लयो वा अथवा आत्मनि लयो वा इति कुतः संशयः इत्युक्तौ तत्र वाक्यद्वयं वर्तते एवमेवास्य परिद्रष्टुः इमाः षोडशकलाः पुरुषायणाः पुरुषं प्राप्य अस्तङ्गच्छन्ति इति वर्तते एवमेव अस्य परिद्रष्टुः नाम तत्त्वज्ञानिनः परितः ब्रह्म पश्यति यः सर्वत्र ब्रह्म यः पश्यति सः परिद्रष्टा ज्ञानी तस्य षोडशकलाः इत्युक्तौ इन्द्रियादीनि सर्वाणि नाम यत् सूक्ष्मशरीरम् इत्युच्यते तत् षोडशकलाः पुरुषायणाः पुरुषं प्रति अयनं येषान्ते पुरुषायणाः पुरुषं प्रति आगच्छन्तः पुरुषं प्राप्य अस्तङ्गच्छन्ति नाम आत्मानं प्राप्य आत्मन्येव अस्तङ्गच्छन्ति इति एकत्र आत्मनिलयः श्रूयते अपरत्र तु गताः कलाः 15 प्रतिष्ठाः इत्युक्तौ स्वकारणानि स्वप्रकृतिद्रव्याणि इत्युक्तौ इति एवञ्च स्वप्रतिष्ठाः इति द्वितीया बहुवचनं स्त्रीलिङ्गे एवञ्च प्रतिष्ठाः गत्वा तत्र लयं प्राप्नुवन्ति स्वस्वप्रकृतिषु लयं प्राप्नुवन्ति इति अपरत्र श्रुतौ वर्तते इदानीं परस्परविरुद्धत्वात् शङ्का नाम ब्रह्मज्ञानिनां मरणानन्तरं नाम वस्तुतः मरणमिति न वक्तव्यं किन्तु व्यवहारार्थं तथा उच्यते मरणम् इति वस्तुतः तेषां मरणम् इति नास्ति लोकप्रसिद्धदृष्ट्या मरणमिति व्यवहारः क्रियते केवलं नाम तेषां तदनन्तरं देहत्यागानन्तरं प्रारब्धपरिसमाप्त्यनन्तरं कर्म नाम इन्द्रियाणां नाशो भवति खलु तेषाम् इन्द्रियाणां स्वस्वप्रकृतिषु लयो वा आत्मनि लयो वा इति शङ्का इति नाम श्रुतिद्वयविरोधात् शङ्कायां तत्र उच्यते तत्र पूर्वपक्षस्तावत् गताः कलाः 15 प्रतिष्ठा इति यतः स्वप्रकृतिष्वेव लयः वक्तव्यः खलु भवतु तत्र स्वस्वप्रकृतिष्वेव लयः घटादिवत् इति तत्र पूर्वपक्षः सिद्धान्तस्तावत् आत्मन्येव लयः इति तत्र युक्तिः का वर्तते कुत्रचित् गतमिदम् एकं निमेषं तिष्ठतु तत्र युक्तिः कापि नास्ति स्पष्टम् इदं चिन्त्यताम् यदा तु ब्रह्मज्ञानम् उत्पद्यते तदा उच्छेदः वक्तव्यः उच्छेदो नाम स्वकारणेन सह अधिष्ठाने लयः वक्तव्यः खलु नाम इदानीं शुक्तौ रजतभ्रमः जातः रजतभ्रमानन्तरं इदं न रजतम् अपि तु शुक्तिरेव इति तत्त्वज्ञानोत्तरं रजतस्य तदधिष्ठाने शुक्त्यवच्छिन्नचैतन्ये लयः वक्तव्यः एवमेव अत्रापि वागादीनां यद् अधिष्ठानम् आत्मा तत्रैव लयः वक्तव्यः यतः ब्रह्मज्ञानम् उत्पन्नं बाधकस्य ज्ञानस्य उत्पन्नत्वात् अत्र अधिष्ठाने एव लयः वक्तव्यः इति सिद्धान्तः तत्र हो तत्र पुनः प्रश्नं करोति पूर्वपक्षी ननु गताः कलाः 15 प्रतिष्ठाः इति विद्वद्विषया एव अपरा श्रुतिः परस्मादात्मनः अन्यत्रापि कलानां प्रलयम् भवतु
खलु अस्ति खलु विद्वद्विषये विद्वद्विषयपरा एव श्रुतिः अन्यत्र आत्मनः अन्यत्र स्वस्वप्रकृतिषु पञ्चभूतेषु लयं वदति खलु इति चेत् न, सा खलु व्यवहारापेक्षा। पार्थिवाद्याः कलाः पार्थिव्यादिरेव स्वप्रकृतिः अपीयन्ति। इतरा तु विद्वत्प्रतिपत्त्यपेक्षा, इतरा तु विद्वत्प्रतिपत्त्यपेक्षा कृत्स्नं कलाजातं परब्रह्मविदः ब्रह्मैव सम्पद्यते इति, तस्मात् अदोषः। मात्र किं वक्तव्यं, सिद्धान्तलेशसङ्ग्रहे अस्य सम्यक् नाम अस्यैव सारः तत्र सम्यक् प्रतिपादितः सिद्धान्तलेशसङ्ग्रहे। किमिति इत्युक्तौ तत्र विदुषां ज्ञानिनां मरणकाले तत् परिसरवर्तिनः भवन्ति खलु, ते एवं चिन्तयन्ति। नाम सर्वेषां शरीरं नाम स्थूलं शरीरं यथा भूमौ लयं प्राप्नोति तथा तदीय इन्द्रियाणामपि स्वस्वप्रकृतिषु लयः भवति, इन्द्रियाणां स्वस्वप्रकृतिष्वेव लयः इति तत् परिसरवर्तिनः चिन्तयन्ति। वस्तुतस्तु तत्त्वदृष्ट्या तु किं भवति इत्युक्तौ बाधकस्य ज्ञानस्य विद्यमानत्वात् उच्छेदरूपः एव प्रलयः वक्तव्यः। उच्छेदो नाम अधिष्ठाने लयः, अधिष्ठानम् आत्मैव, अतः आत्मन्येव तेषां लयः इति एका श्रुतिः वस्तुतत्त्वं बोधयति, अपरा श्रुतिः व्यावहारिकं विषयं बोधयति। इति विषयभेदेन अनयोः विरोधः कोऽपि नास्ति। भवतु अवगतः, अधिकरणमिदम् अवगतं? आचार्य। तवान् गूढः विषयः अपि कोऽपि नास्ति अत्र। भवतु अविभागो वचनात्, अविभागो वचनात् इति पूर्वमपि आगतम् अस्माकं, तदिदानीं पश्यामः। स पुनर्विदुषः कलाप्रलयः किम् इतरेषामिव सावशेषो भवति आहोस्वित् निरवशेषः इति। कलाप्रलयो नाम उक्त नाम कलानाम् इन्द्रियादीनां प्रलयः इति। स पुनः विदुषः कलाप्रलयः किम् इतरेषाम् अज्ञानिनामिव सावशेषो भवति आहोस्मिन् निरवशेषः। सावशेषः इत्युक्तौ स्वरूपतः प्रलयो भवति, किन्तु तत्प्रधानत्वं संस्काररूपेण अवस्थानं, वृत्तिं विना नाम कार्यं विना संस्काररूपेण अवस्थानम् इति पूर्वम् अस्माभिः चिन्तितं खलु अज्ञानविषये, अज्ञानिनाम् उत्क्रान्तिविषये यत् चिन्तितं तद्वत् इतरेषाम् अज्ञानिनामिव सावशेषः भवति आहोस्मिन् निरवशेषः इति तत्र जिज्ञासा। तत्र प्रलयसामान्यात् शक्त्यवशेषता प्रसक्तौ, शक्त्यवशेषः नाम संस्कारमात्रेण अवस्थानं, तथा नाम प्रलयसामान्यात् कलाप्रलयत्वाविशेषात् अज्ञानिनां यथा कलाप्रलयः ज्ञानिनामपि तथैव भवतु कलाप्रलयत्वात् उभयोरपि इति चेत् अविभागापत्तेरिति, अविभागो वचनात्। कुतः वचनात्? तथा हि कलाप्रलयमुक्त्वा वक्ति भिद्येते तासां नामरूपे पुरुष इत्येवं प्रोच्यते स एषः अकलः अमृतः भवति इति। नाम तत्र विभागं कृत्वा, नाम अज्ञानिनः सकाशात् ज्ञानिनं विभज्य भिद्येते तासां नामरूपे भिद्येते तस्य विदुषः पुरुष इत्येवं प्रोच्यते, स आत्मा केवलम् अवशिष्टो भवति। पुरुषः इत्युक्तौ चैतन्यमात्रम् आत्मा इति। स एषः अकलः, कलारहितः। यदि शक्त्यवशेषः वर्तते तर्हि अयम् अकलो न भवति, सकलत्वं तदापि आगच्छति, संस्काररूपेण अवस्थानेपि सकलत्वम् आगच्छति, किन्तु अकलः कलारहितः अयम् एवम् अमृतः मरणधर्मरहितः भवति इति तत्र विभागं कृत्वा प्रतिपादनात्
एतेषामपि सर्वेषां कलाप्रलयसाम्ये श्रुत्युक्तरीत्या विभाग असम्भवात् एतेषां विदुषां प्रलयः निरवशेषः इत्येव वक्तव्यम् इति अविद्यानिमित्तानां च कलानां न विद्यानिमित्ते प्रलये सावशेषत्वोपपत्तिः इदानीं कलाः कुतः तिष्ठन्ति अज्ञानवशात् अज्ञानेन कल्पिताः कलाः इदानीं ज्ञानेन अज्ञानस्यैव निवृत्तौ उपादानस्य भङ्गे सति उपादेयाः कलाः कथं तिष्ठन्ति अतः निष्कलत्वम् अवश्यं वक्तव्यं तस्य च तेषां सावशेषत्वं न सम्भवति सावशेषप्रलयः ज्ञानविषये न सम्भवति तस्मात् अविभाग एव अविभागः इत्यनेन सम्पूर्ण विभागेन नाम आत्मा आत्मतः विभज्य पृथक् स्वरूपेण नाम पृथक् शक्तिरूपेण संस्काररूपेण अवस्थानम् इति किमपि नास्ति आत्मनि सम्पूर्णप्रलय एव इत्यभिप्रायः भवतु अवगतं खलु अग्रे गच्छामि आम् तदोकोधिकरणम् तदोकोग्रज्वलनं तत्प्रकाशितद्वारो विद्यासामर्थ्यात् तच्छेषगत्यनुस्मृति योगाच्च हार्दानुगृहीतशताधिकया इति ब्रह्मसूत्रेषु दीर्घं सूत्रमिदमेव वर्तते अतीव दीर्घं सूत्रं नाम उपासना कथं कर्तव्या इति अत्र किञ्चित् सूच्यते नाम अस्माभिः उपासना इत्युक्तौ केवलं देवं चिन्तयित्वा उपासना क्रियते खलु देवेन साकम् उपासना फलस्यापि तत्र चिन्तना अपेक्षते इति अत्र वर्तते नाम अत एव सर्वत्र स्तोत्रपाठादिषु किं भवति अन्ते फलश्रुतिरपि भवति अवश्यं फलश्रुतिमपि अत्यक्त्वा पठनं कर्तव्यं नाम अस्माकं फलम् अपेक्षितं वा न वा इति अन्यः विचारः किन्तु उपासकाः तत्र फलं योजयित्वा फलमपि योजयित्वा फलध्यानपूर्वकमेव देवस्यापि ध्यानं कर्तव्यं नाम फलस्य प्राधान्यं न दातव्यं तथापि देवध्यानावसरे तत् पूजाफलस्यापि किञ्चित् ध्याने स्थापनं कर्तव्यं तदा किं भवति इतोपि किञ्चित् उत्साहः आगच्छति इत्यादिकं भवति तदेकवारं पश्यामि समाप्ता प्रासङ्गिकी परविद्यागता चिन्ता वस्तुतः किं चलति अपरविद्याविषये एव विचारः चलति खलु तत्र उत्क्रान्तिः इत्यादिकम् आरभ्य अपरविद्याविषये एव चिन्ता आगता मध्ये प्रसङ्गात् परविद्याविषये विचारः आगतः ज्ञानविषये तत्त्वज्ञानविषये विचारः आगतः भवतु सा समाप्ता सम्प्रति तु अपरविद्याविषयामेव चिन्ताम् अनुवर्तयति आचार्यः अपरविद्याविषयामेव चिन्ताम् अनुवर्तयति समाना च आश्रित्युपक्रमात् विद्वदविदुषोः उत्क्रान्तिः इत्युक्तम् पूर्वमुक्तं खलु उत्क्रान्तिः समाना मार्गप्राप्तिपर्यन्तम् इति तत्र स्थापितम् तमिदानीं श्रुत्युपक्रमं दर्शयति तं श्रुत्युपक्रमम् इदानीं नाम तत्र मार्गग्रहणं कथं भवति इति इदानीं वदति आचार्यः तस्य उपसंहृतवागादिकलापस्य उच्चिक्रमिषतः विज्ञानात्मनः ओकः आयतनं हृदयम् अत्र पश्यतु अत्र मध्ये किं भवति तदोकोग्रज्वलनं तत्प्रकाशितद्वारो विद्यासामर्थ्यात् तच्छेषगत्यनुस्मृतियोगाच्च हार्दानुगृहीतशताधिकया इति सूत्रस्य व्याख्यानमात्रेण अत्र अधिकरणस्य विवक्षितः अर्थः समाप्तो भवति तत्र एकैकस्य पदस्य अर्थकथन अवसरे तत्र प्रमाणमपि दर्शयन्ति मध्ये श्रुतिवाक्यादिकमपि आगच्छति अतः जागरूकतया तत्र श्रुतिवाक्यम् उपोद्बलकं वाक्यं कियत्पर्यन्तं वर्तते सूत्रस्य व्याख्यानं कियत्पर्यन्तं वर्तते इति किञ्चित् दृष्टिः प्रसारणीया सूत्रव्याख्यानं किमस्ति इति
तत्र निष्कृष्य अवगम्यते चेत् इतोपि सम्यक् बोधः भवति। भवतु तत्र पश्यामः। हा, इदानीं तत्र तदोकः इत्युक्तौ तत् नाम तस्य विज्ञानात्मनः जीवस्य ओकः आयतनम् नाम यः उपासकः, इदानीम् उपासकः इत्येव चिन्तयतु। तस्य उपासकस्य उच्चिक्रमिषतः उद्गच्छतः बहिरागच्छतः नाम उपरि गच्छतः तस्य आयतनं यद्वर्तते हृदयं स एतास्तेजोमात्राः समभ्याददानः हृदयमेव अन्ववक्रामति इति श्रुतेः। नाम अत्र ओकः इत्यनेन हृदयमित्येव अर्थः कुतः स्वीकृतः इत्युक्तौ स एताः तेजोमात्राः समभ्याददानः हृदयमेव अन्ववक्रामति। तेजोमात्राः हृदयमेव अन्ववक्रामन्ति नाम हृदयमेव प्राप्नुवन्ति अन्ते मरणकाले। नाम अस्माभिः क्रमः स्वीकृतः खलु, वाङ् मनसि सम्पद्यते मनः प्राणे प्राणस्तेजसि तेजः परस्यां देवतायाम् इति। परस्यां देवतायां तेजः गच्छति इत्युक्तौ कुत्र गच्छति? अत्रैव हार्दाकाशे। हार्दाकाशे या परादेवता वर्तते, परादेवता सर्वत्र वर्तते, अत्र हार्दाकाशे या परादेवता तत्र गच्छति। नाम किं भवति अन्ततो गत्वा? अयं जीवः मरणकाले कुत्र गच्छति? हार्दाकाशं गच्छति। अतः तस्य ओकः आयतनं किं? हृदयम्। तदोकोग्रज्वलनम्, ओकस्य अग्रभागः यः वर्तते तस्य अग्रभागस्य ज्वलनं भवति। ज्वलनम् इत्युक्तौ आग्लगातः इति न चिन्तनीयं, वह्निर्न भवति। तत्र ज्वलनम् इत्युक्तौ ज्ञानरूपं ज्वलनं तत्र अभिप्रेतं। तदेव पश्यन्ति, तदेव वदन्ति। ओकः आयतनं हृदयं, तत्र किं भवति? तदग्रप्रज्वलनपूर्विका चक्षुरादि स्थानापादना च उत्क्रान्तिः श्रूयते। नाम तत्र ज्वलनपूर्विका उत्क्रान्तिः श्रूयते। तस्य हैतस्य हृदयस्य अग्रं प्रद्योतते। तस्य उपासकस्य हृदयस्य अग्रं प्रद्योतते, ज्वलति, प्रकाशते। तेन प्रद्योतेन एषः आत्मा निष्क्रमति। नाम मार्गस्य नाम कुत्र गन्तव्यम् इति तु मार्गापेक्षा वर्तते खलु, मार्गप्रकाशः अपेक्षते खलु, आलोकः अपेक्षते गन्तुम्। आलोकः कथम् आगच्छति इत्युक्तौ हृदयाग्रं तत्र ज्वलति, ज्ञानप्रकाशं ददाति। तादृशज्ञानप्रकाशेन प्रकाशितं द्वारं स्वीकृत्य अयं बहिर्गच्छति इति वक्तव्यम्। तस्य हृदयस्य अग्रं प्रद्योतते, तेन प्रद्योतेन एषः आत्मा निष्क्रमति, बहिर्गच्छति। चक्षुष्टो वा मूर्धो वा अन्येभ्यो वा शरीरदेशेभ्यः यथा कथञ्चित् तत् नाम तत्तत् पुण्यबलवशात् चक्षुष्टो वा मूर्धो वा मूर्ध्नो वा यथा कथञ्चित् बहिरागच्छति। तत्र प्रकाशकं किं वर्तते? अग्रज्वलनं तत्। सा किम् अनियमेन विद्वदविदुषोः भवति, अथ अस्ति कश्चित् विदुषः विशेषनियमः इति विचिकित्सायां श्रुत्य विशेषात् अनियमप्राप्तौ आचष्टे। नाम इदानीम् अस्माभिः चिन्तितं खलु, चक्षुष्टो वा मूर्ध्नो वा अन्येभ्यो वा शरीरदेशेभ्यः इत्युक्तौ सः उपासको वा भवतु कर्मी वा भवतु, यः कोऽपि अनियमेन कथञ्चित् बहिरागच्छति इति तु न चिन्तनीयम्। तथैव भवतु मूर्ध्नो वा, नाम कदाचित् वदन्ति खलु, 3 वा आगच्छतु 4 वा आगच्छतु कदाचित् आगच्छतु इति वदन्ति। तदा अनियमः कदापि गन्तुं शक्यते। तथा अस्ति खलु इति चिन्ता इति शङ्कायां पूर्वपक्षे सति तथा नास्ति। अत्र अनियमः न विवक्षितः, वाकारः अनियमविषये नास्ति, अपि तु विभागार्थमेव अधिकारिभेदेनैव तत्र वाकारः प्रयुक्तः। एवञ्च तत्र पश्यतु, आचष्टे समानेभिः
विद्वदविदुषोः हृदयाग्रप्रद्योतने तत्प्रकाशितद्वारत्वे च मूर्धस्थानादेव विद्वान् निष्क्रमति स्थानान्तरेभ्यस्तु इतरे अवगतं नाम तदोकोग्रज्वलनं तत्प्रकाशितद्वारः द्वारं तेन प्रकाशितम् इत्येतावत्पर्यन्तं समानम् उभयोः किन्तु उपासकस्य मूर्धादेशात् बहिरागमनम् अन्येषां तु कर्मिणाम् इतरेभ्यः शरीरदेशेभ्यः बहिरागमनम् इति विशेषः वक्तव्यः कुतः इत्युक्तौ विद्यासामर्थ्यात् तदेव तत्प्रकाशितद्वारो विद्यासामर्थ्यात् सूत्रे वर्तते विद्यासामर्थ्यात् इति यदि विद्वानपि इतरवत् यतः कुतश्चित् देहदेशात् उत्क्रमेत् नैव उत्कृष्टं लोकं लभेत खलु इतरवत् बहिरागच्छति चेत् उत्कृष्टं लोकं न लभेत तत्र अनर्थिकैव विद्या स्यात् तथा सति तच्छेषगत्यनुस्मृतियोगाच्च विद्यासामर्थ्यात् सः मूर्धादेशादेव बहिरागच्छति इत्युक्तम् अन्यः अपि हेतुरुच्यते तच्छेषगत्यनुस्मृतियोगाच्च अस्माभिः पूर्वं चिन्तितं खलु फलमपि चिन्तनीयम् इति तदेव तच्छेषः शेषमित्युक्तौ अङ्गम् इत्युच्यते खलु नाम उपासनायाः अङ्गभूता या गतिः उपासनायाः अङ्गभूता गतिः वर्तते खलु एवञ्च उपासनायाः अङ्गभूता या गतिः तच्छेषगत्यनुस्मृतिः गतेः अनुस्मरणम् एवञ्च उपासनावेलायाम् उपासनाङ्गभूतायाः गतेरपि स्मरणं कृतं तेन उपासकेन एवञ्च अस्य उपासनस्य यत् फलं भवति नाम एतादृशमार्गे गमनम् इति फलं यद् भवति तादृशगमनस्यापि पूर्वम् उपासितत्वात् अनेनैव मार्गेण सः बहिरागच्छति नाम मरणकाले एवं ज्योतिः बहिरागच्छति मूर्धादेशात् बहिर्गत्वा तथा ब्रह्मलोकं गच्छामि इति चिन्तयन्नेव सः उपासनां करोति अतः तस्मिन्नेव द्वारे सः बहिर्गच्छति देहान्तरात् बहिर्न आगच्छति इति नाम देहभागान्तरात् बहिर्नागच्छति तदेव पश्यतु विद्यासामर्थ्यात् जातं तच्छेषगत्यनुस्मृतियोगाच्च विद्याशेषभूता च या मूर्धन्यनाडीसम्बद्धा गतिः अनुशीलयितव्या विद्याविशेषेषु विहिता तदपि विहितं विद्याविशेषेषु इदानीं दहराकाशविद्या वा भवतु पञ्चाग्निविद्या वा भवतु तादृशविद्यासु अयं मार्गः अपि ध्येयत्वेन विहितः उपास्यत्वेन अयं मार्गः विहितः अतः तदङ्गत्वेन उपास्यत्वेन विहितत्वात् अयम् उपासनां करोति उपासनां कृतवान् इति कृत्वा अपि सः मूर्धादेशादेव बहिरागच्छति इति अनुशीलयितव्या ताम् अभ्यस्यन् तयैव प्रतिष्ठितः इति युक्तं नाम यं मार्गं पूर्वम् अभ्यसति तेनैव मार्गेण बहिरागच्छति इति वक्तुं युक्तम् अन्यथा तादृश गतेः अनुस्मरणं यद् विहितं श्रुतौ तद् निरर्थकं स्यात् खलु नाम कंचन पुरुषं बेङ्गलूरुतः डेल्ली प्रेषणीयं वर्तते तम् आनीय इतः कलकत्ता एवं गन्तव्यम् अस्ति इति बेङ्गलूरुतः कलकत्ता कथं गन्तव्यम् इति मार्गोपदेशे सति सः दिल्लीं गन्तुं प्रभवति वा न प्रभवति न ज्ञायते खलु नाम बेङ्गलूरुतः कलकत्ता गन्तुमेव मार्गं सः अभ्यस्तवान् एतावत्पर्यन्तं बेङ्गलूरुतः दिल्ली कथं गन्तव्यं सः न जानाति अतः प्रकृतेऽपि किमस्ति उपासकस्य मूर्धन्यनाडीद्वारा बहिर्गमनपूर्वकं ब्रह्मलोकप्राप्तिरूपफलं ध्येयत्वेन उपास्यत्वेन यतः उपदिष्टं तेनैव ज्ञायते तेनैव मार्गेण अयं गच्छति इति
खलु एवञ्च तस्मात् हृदयालयेन ब्रह्मण तत्र अस्ति ताम् अभ्यस्यन् तयैव प्रतिष्ठितः इति युक्तम् तस्मात् हृदयालयेन ब्रह्मणा सु उपासितेन अनुगृहीतः तत्र पश्यतु विद्यासामर्थ्यात् तच्छेषगत्यनुस्मृति योगाच्च हार्दानुगृहीतः हार्देन ब्रह्मणा अनुगृहीतः सन् हार्दं ब्रह्म हृदयालयेन ब्रह्मणा सु उपासितेन अनुगृहीतः तद्भावं समापन्नः विद्वान् शताधिकया हार्दानुगृहीत शताधिकया इति वर्तते नाम तद्भावं समापन्नः विद्वान् मूर्धन्यैव शताधिकया शतात् अतिरिक्तया एकशततम्या नाड्या निष्क्रमति इतराभिरितरे तत्र पूर्वमपि अस्माभिः आलोचितं शतञ्चैका च हृदयस्य नाड्यः हृदयस्य प्रधाननाड्यः शतम् एका च सा अतिरिक्ता एका नाडी वर्तते खलु सैव सुषुम्ना नाडी अत्र उच्यते खलु इदानीम् इदं नाडी इति शताधिका नाडी इयमेव शताधिका नाडी अनया नाड्या सः बहिर्गच्छति मूर्धन्या नाडी तद्वारा बहिर्गच्छति तथा हि हार्दविद्यां प्रस्तुत्य समामनन्ति शतञ्चैका च हृदयस्य नाड्यः तासां मूर्धानमभिनिसृतैका तयोर्ध्वमायन् अमृतत्वमेति विश्वङ्गन्या उत्क्रमणे भवन्ति विश्वगतयः अन्याः भवन्ति खलु ताः गतयः अन्ये उपसरन्ति इति अनुसरन्ति सम्यक् एवञ्च अवगतं खलु अत्र क्लिष्टं वर्तते नाम सूत्रस्थ एकैकस्य पदस्य व्याख्यानं कृत्वा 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 अधिकरणरचना कृता अतः किञ्चित् सूक्ष्मं दृष्ट्वा अस्य अधिकरणस्य अध्ययनं कर्तव्यम् आचार्य पृच्छतु यः अविद्वान् वर्तते श्रूयते खलु किं भो श्रूयते वदतु विद्वान् मार्गम् अभ्यसति इति कृत्वा सः तेनैव मार्गेण गच्छति अविद्वान् अभ्यसति चेत् अविद्वान् अपि यदि अमुं मार्गं यदि अभ्यस्यति तर्हि का गतिः इति सोऽपि अनयैव मार्गेण अनयैव गत्या बहिरागच्छति वा इति वस्तुतः तत्र विधिरपि अपेक्षते विधिपूर्वक अनुष्ठानस्यैव फलवत्वं दृष्टं नाम इदानीं एवं चिन्तयतु अहं ब्राह्मणः अहं गत्वा राजसूययागं कृतवान् तर्हि मम स्वराज्यकामनापूर्तिर्भवति वा इत्युक्तौ नैव भवति यतः मम तत्र अधिकारो नास्ति विधिर्नास्ति विधिपूर्वक अनुष्ठाने एव फलम् एवञ्च ये उपासकः नाम ज्ञानी अज्ञानी इति विभागः अत्र नास्ति उपासकः अज्ञानी इत्युक्तौ केवलकर्मी उपासनां विहाय केवलं कर्म यः करोति कर्मी सः अत्र अज्ञानी इति केवलम् उच्यते एवञ्च यदि सः विधिमनुसृत्य उपास्यं नाम हार्दं ब्रह्म एवं गतिञ्च उभयमपि मिलित्वा यथाविधि यदि करोति तर्हि अनेनैव द्वारेण बहिर्गच्छति यदि केवलं मार्गमात्रम् अनुचिन्तयति तर्हि नैव गच्छति यदि केवलं हार्दं दैवं केवलम् उपासनां करोति तदापि न गच्छति साङ्गानुष्ठानस्यैव फलं केवलं तत्र उपास्यं नाम यथाविधि अत एव यथाविधि अनुष्ठानं कर्तव्यं विधिः यथा वर्तते तत् सम्यक् ज्ञात्वैव उपासनादिकं कर्तव्यं यदि गत्यादिकं त्यक्त्वा केवलं तत्र हार्दं तत्त्वं मात्रं यदि उपासते तर्हि फलान्तरं किञ्चित् स्यात् एवं रीत्या गमनं न स्यात् तस्य यतः सम्यक् अनुष्ठितं न भवति खलु प्रश्नः शान्तः शङ्कान्तरं किमपि अस्ति वा नास्ति भवतु एवञ्च अधिकरणमिदं समाप्तं खलु अन्येषामपि प्रश्नाः केऽपि सन्ति चेत् पृच्छन्तु अथवा अत्र समापयामः
यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपाङ्काम् शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्।